श्री स्वामी समर्थ जय जय स्वामी समर्थ आषाढी एकादशी कुठली एकादशी किंवा दररोज सकाळ संध्याकाळी श्री श्रीपांडुरंगाष्टकम अवश्य पठनश्रवण करावं विठ्ठल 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 महायोगपीठे तटे भीमरथ्या वरम पुंडरी काय दा तू मुनींद्रे समागत्य तिष्ठन्तमानन्दकन्दं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं त्वरिद्वासीलमेघावभासं रमामन्दिरं सुन्दरं चित्प्रकाशं वरं तिष्ठिकायां समन्यस्तपादं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् प्रमाणं भवाब्देरिदं मामकानां नितम्भः कराभ्यां धृतो येन तस्मात् विधातुर्वसत्ते धृतो नाभिकोषा परब्रह्मलिङ्गं भजे पाण्डुरङ्गं स्फुरत् कौस्तुभालं कृतं कण्ठदेशे श्रियाजुष्टकेयूरकं श्रीनिवासम् शिवं शान्तमिड्यं वरं लोकपालं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् शरच्चन्द्रबिम्बाननं चारुहासं लसत्कुण्डलक्रान्तगण्ढस्थलाङ्गं जपारागबिम्बाधरं कज्जनेत्रं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् किरीटोज्वलत्सर्वदिकप्रान्तभागं सुरेरर्चितं दिव्यरत्नेन नर्घे त्रिभङ्गाकृतिं बर्हमालावतंसं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं विभुं वेणुनादं चरन्तं दुरन्तं स्वयं लीलयागोपवेशं दधानम् गवामृन्दकानन्दनं चारुहासं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् अजं रुक्मिणिप्राणसञ्जीवनन्तं परं धामकैवल्यमेकं तुरीयं प्रसन्नं प्रपन्नार्तिहं देवदेवं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् इति श्रीमद् शङ्कराचार्यविरचितं पाण्डुरङ्गाष्टकं सम्पूर्णं श्रीस्वामी समर्थ